यद्यत्कर्म करोति तत्तदखिलं शुद्धोतमाराधनम् करचरणकृतं वा कमवाक्कायजं वा श्रवणलैरजं वा मानसं वा पराधं विहितमविहितं वा सापराधं तत्क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दर्शवादेवहन्तं नागं पाशं च खण्डां प्रलयहुतवहं शाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि वन्दे शम्भुमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे वन्नकभूषणं मृगधरं वन्दे वसूनाम्पतिं वन्दे सूर्यशशाङ्कवर्णिनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं चारदं वन्दे शिवं शङ्करम् हर नमः पार्वतीपतये हर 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 शम्भो शङ्कर।